सर्वेभ्यो नमो नमः। संस्कृत जगता सम्बद्धैः विभिन्नैः क्रियाकलापैः संवलिते संस्कृत साप्ताहिकी इति कार्यक्रमे भवतां समेषां स्वागतं व्याहरामि। अहमस्मि कार्यक्रमस्य उद्घोषिका निधि तिवारी। पुनरेकवारं नमस्करोमि। श्रोतारः आयान्तु सुभाषित प्रभागं प्रति। एनं प्रभागं प्रस्तौति डॉक्टर रूपलाल शर्मा। केयूरा न विभूषयन्ति पुरुषम् हारा न चन्द्रोज्ज्वला न स्नानं न विलेपनं न कुसुमम् नालङ्कृतो मूर्धजा वाण्येका समलङ्करोति पुरुषम् या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततम् वाग्भूषणम् भूषणम् वाग्भूषणम् भूषणम्। अर्थात बाजूबंद, चंद्रमा के समान मोतियों के हार, स्नान, चंदन आदि के लेपन, फूलों के श्रृंगार और संवारे हुए बालों से पुरुष की शोभा नहीं होती। पुरुष की शोभा केवल संस्कृत अर्थात संस्कार की हुई वाणी से ही होती है, क्योंकि कालक्रम से सभी आभूषण नष्ट हो जाते हैं, परंतु वाणी रूपी भूषण ही सदैव रहता है। धन्यवादाः भवते शर्मणि। प्रियाः बान्धवाः, अधुना समयः आगतः प्रसङ्गप्रभागस्य। प्रसङ्गप्रभागः प्रस्तूयते नरेन्द्रदत्त सेमवालेन। पशूनापतिं पापनाशं परेशं गजेन्द्रस्य कृतिं वसानं वरेण्यं जटाजूटमध्ये स्फुरद्गाङ्गवारिं महादेवमेकं स्मरामि स्मरारिम्। महेशं सुरेशं सुरारार्तिनाशं विभुं विश्वनाथं विभूत्यङ्गभूषं विरूपाक्षमिन्द्वर्कवह्नित्रिनेत्रं सदानन्दमीडे प्रभुं पञ्चवक्त्रम्। साधुवादाः भवति। अयि मे श्रोतृवृन्दाः, साम्प्रतं साप्ताहिकी वार्तायाः क्रमो समागतः, यस्मिन् भवन्तः कर्णगोचरी करिष्यन्ति दैशिक वैदेशिकभ्यां सम्बन्धिताः वार्ताः। वार्तेयं प्रस्तूयते सुषमा शर्मणा। G20 समूहस्य स्वास्थ्य मन्त्रिणां 3 दिवसीयोपवेशनं गान्धीनगरे आयोज्यते। राष्ट्रपतिः द्रौपदी मुर्मुः दिवसात्मकं यात्रायै पश्चिम बंगाल प्रदेशे स्थित्वा मेरा बंगाल नशामुक्त बंगाल इति नामधेयम् अभियानं शुभारम्भितम्। 4 दिवसीय यूथ 20 सम्मेलनम् उत्तर प्रदेशे वाराणस्यां प्रारब्धम्। विश्व स्वास्थ्य संगठन पारंपरिक औषध वैश्विक शिखरोपवेशनं गुजरात राज्ये गान्धीनगरे प्रारब्धम्। राजमार्ग मन्त्रिणा नितिन गडकरिणा भीषण वृष्टेः क्षतिग्रस्त साहाय्योद्धार कार्याणां च हिमाचल प्रदेशे समीक्षा विहिता। संयुक्त अरब अमीरात देशेन भारत देशीय उत्तर राज्ययोः भीषण वृष्टेः जलपूर प्रभावित पीडितानालक्ष्य सम्भूय कार्याचरणाय ऐक्य भावना प्रदर्शिता। धन्यवादाः भवत्यै। यद्यदाचरति श्रेष्ठस्तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। अर्थात महापुरुषाः यथा आचरन्ति तथैव सामान्यजनाः तेषाम् अनुसरणं कुर्वन्ति।
तर्हि प्रस्तुमस्तावत् अद्यतनीयां ज्ञानविज्ञानवार्ताम्। अस्मिन् क्रमे अस्माकं समक्षं विराजन्ते केन्द्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरस्य निदेशकाः प्रोफेसर रमाकान्त पाण्डे महाभागाः। तैः सह संवादं साधयति मम सहयोगिनी निधिः झा। तर्हि श्रूयन्ताम्। प्रियांसः श्रोतारः, विदितचरमेव हि भवताम् सतां हि सङ्गः सकलं प्रसूते इति। सज्जनाः हि ज्ञानमार्गस्य परमनिदानभूताः भवन्ति। तस्मादेव कारणात् तेषां माध्यमेन वयं स्वात्मनः श्रोतृवृन्दांश्च उपकर्तुं प्रभवामः। अतः ज्ञानविज्ञाननिदर्शिन्यां प्रभागे महाजनानां प्रत्यक्ष वचनम् अवधारयामः। अद्यास्माकं सन्निधौ विद्यन्ते विद्वत्तल्लजाः साहित्य सिन्धवः प्रोफेसर रमाकान्त पाण्डेय महाभागाः। इमे आचार्याः केन्द्रीय संस्कृत विश्वविद्यालये भोपाल परिसरस्य निदेशकाः वर्तन्ते। पंडित प्रवराणां हर्षातिरेकाभिनन्दन वचोभिः आकाशवाणी पक्षतः अहं निधि झाः हार्दिकम् अभिनन्दनं स्वागतं च व्याहरामि। धन्यवादः। मान्यवर्याः, साक्षात्कार प्रभागस्य प्रथमे अंशे प्रश्नः यत् संस्कृतभाषायाः वर्तमाने वैज्ञानिके आधुनिके च युगे का आवश्यकता उपयोगिता वा वर्तते। सामान्याः जनाः कथमनया भाषया लाभान्विताः भवितुं शक्नुवन्ति। संस्कृतं केवलं भाषा नास्ति, तस्यां सांस्कृतिकः, ऐतिहासिकः, आध्यात्मिकश्च कश्चन प्रवाहः वर्तते। यः कोऽपि युगः भवतु, मानवजीवनं केवलं विज्ञानेन न प्रचलति। जीवनं सदा सर्वदा संस्कृत्या, साहित्येन, अध्यात्मभावनया च अनुस्यूतं भवति। अतः संस्कृतभाषायाः आवश्यकता सर्वदा वर्तते। ज्ञानेन विज्ञानं भवति, विज्ञानेन काचित् विशेषप्राप्तिः भवति अस्माकम्। अतः संस्कृतमाध्यमेन साहित्यिकं, प्राचीनं, वैज्ञानिकं च अनुभवं प्राप्य जनाः संसारे सुखिनः भवितुम् अर्हन्ति। यावदहं जानामि, संस्कृते केवलम् अध्यात्म विद्या नास्ति, केवलं कर्मकाण्ड विद्या नास्ति, केवलं वेदाः न सन्ति, केवलम् उपनिषदः न सन्ति, अपितु तेषु ग्रन्थेषु काचित् अस्माकं प्राचीना वैज्ञानिकी परम्परा अपि अनुस्यूता वर्तते। भवती जानाति यत् अस्माकं राष्ट्रे प्राचीनकालादेव धातुविज्ञानं विलसति। प्राचीनकालादेव अस्माकं राष्ट्रे कृषिविज्ञानं विलसति, परमाणुविज्ञानं विलसति, शस्त्रविद्या विलसति, अथ च अनेकानि शास्त्राणि यानि खलु अस्मान् वसुधैव कुटुम्बकम् इति शिक्षयन्ति, तानि सर्वाण्यपि संस्कृतभाषायामेव अनुस्यूतानि सन्ति। अतः तेषां परिज्ञानं संस्कृतभाषायाः परिज्ञानं विना न भवितुमर्हति। अतः यदि वयं भारतं सम्यक्तया ज्ञातुमिच्छामः तर्हि संस्कृतस्य ज्ञानम् अवश्यं भवेत्। भवती एतदपि पृष्टवती यत् सामान्यजनाः ये सन्ति ते संस्कृतेन कथं लाभान्विताः भवितुमर्हन्ति। जनाः सामान्याः भवन्तु अथवा विशिष्टाः भवन्तु, विद्वांसाः भवन्तु अथवा सामान्यशिक्षिताः भवन्तु, सर्वेषां कृते काचित् संस्कृतिः अपेक्षिता भवति, किञ्चित् ज्ञानम् अपेक्षितं भवति। ज्ञानं विना यः कोऽपि मनुष्यः लोके न भवितुमर्हति। अतः संस्कृतं सर्वथा ज्ञानाय अपि आवश्यकं वर्तते। भवती एतदपि जानाति यत् रामायणं संस्कृते वर्तते, महाभारतं संस्कृतभाषायां निबद्धं वर्तते, श्रीमद्भगवद्गीता संस्कृतभाषायां निबद्धा अस्ति, उपनिषदः, दर्शनानि, व्याकरणं, न्यायशास्त्रं, सांख्यशास्त्रं, योगशास्त्रं यत्किमपि अस्ति तत्सर्वं संस्कृतभाषायाम् अनुस्यूतं वर्तते। एतेषां सामान्यजनानामपि व्यवहारे एतेषां शास्त्राणां सर्वत्र व्याप्तिः वर्तते। अतः संस्कृतं सामान्यजनानामपि उपकारिणी भाषा अस्ति इत्यत्र नास्ति कोऽपि सन्देहः। बहु समीचीनम्। मान्याः, सम्प्रति प्रश्नः यत् संस्कृताध्ययनेन साहित्याध्ययनेन वा वर्तमानयुगे छात्राः अध्येतारो वा कथं वृत्त्यवसरान् प्राप्तुं शक्नुवन्ति? कथं छात्राः भाषामिमां पठित्वा सफला भवितुं शक्नुवन्ति? भवती पृष्टवती
यत् संस्कृताध्ययनेन साहित्याध्ययनेन वा वर्तमान युगे छात्राः अध्येतारो वा कथं वृत्त्यवसरान् प्राप्तुं शक्नुवन्ति। वस्तुतः संस्कृतं सर्वभाषाणां जननी वर्तते। अद्यत्वे भवती जानाति यत् संगणक विज्ञानं यद्वर्तते अथवा प्राकृतिक भाषा विज्ञानं यद्वर्तते तत्र सर्वत्र संस्कृतस्य व्याप्तिः अस्ति। यावत् संस्कृतस्य परिज्ञानं नास्ति तावत् यः कोऽपि तस्मिन् क्षेत्रे कार्यं कर्तुं न शक्नोति। अद्यत्वे अस्माभिः सर्वत्र दृश्यते यत् अनुवादस्यापि काचित् परम्परा विलसति। नव शब्द निर्माणस्यापि काचित् आवश्यकता अस्माकं वर्तते, परम्परापि वर्तते। संस्कृते शब्द निर्माणस्य महत् सामर्थ्यम् अस्ति। अतः यदि अस्माकं छात्राः सम्यक्तया साहित्यं पठन्ति तत्र शब्दानां प्राप्तिः भवति, अथ च व्याकरणं पठन्ति तत्र धातूनां परिज्ञानं भविष्यति, प्रत्ययानां परिज्ञानं भविष्यति। अद्य अस्मिन् युगे येषां शब्दानां नव शब्दानां आवश्यकता वर्तते तेषां निर्माणाय संस्कृतभाषायाः महती आवश्यकता, अनुवादाय महती आवश्यकता। ये वैदेशिकाः सन्ति पाश्चात्यदेशीयाः तेऽपि संस्कृतस्य परिज्ञानं प्राप्तुं वाञ्छन्ति। अतः अस्माकं संस्कृतछात्राणां कृते कश्चित् नवीनः अवसरः अद्यत्वे उपलब्धः अस्ति। संस्कृतनाट्यशास्त्रं यद्वर्तते, नाट्यविज्ञानं यद्वर्तते, नाटकानां मञ्चनं यदस्ति, अनुवादस्य कला या वर्तते, पद्यरचनायाः या प्रक्रिया वर्तते, तस्य नव अवसराः अद्यत्वे उपलब्धाः सन्ति। अतः संस्कृतसाहित्यस्य अध्येतारः अथ च संस्कृतभाषायाः अध्येतारः, संस्कृतशास्त्राणां ये अध्येतारः सन्ति ते सर्वेपि वृत्त्यवसरान् प्राप्नुवन्ति। संस्कृते तु वस्तुतः वृत्तेः अवसराः अन्यभाषापेक्षया आधिक्येन सन्ति। यः कोऽपि आङ्ग्लभाषामाध्यमेन यदि वदति तर्हि संस्कृतस्य यदि आङ्ग्लभाषामाध्यमेन सह प्रचारं करोति अथवा संस्कृतशास्त्रेषु निहितं तत्त्वम् आङ्ग्लभाषामाध्यमेन पाठयति अथवा लिखति तर्हि तु वृत्त्यवसराः आधिक्येन लभ्यन्ते। जनाः अस्माकं विज्ञानं ज्ञातुं तथा न समुत्सुकाः सन्ति यथा अस्माकम् अध्यात्मविद्यां ज्ञातुं समुत्सुकाः सन्ति। अतः संस्कृतस्य अद्यापि अवसरः, संस्कृते अद्यापि वृत्त्यवसरः वर्तते, तत्र कोऽपि सन्देहः नास्ति। मान्याः, संवादस्यास्य अन्तिमे चरणे आकाशवाण्याः श्रोतृवर्येभ्यः भवतां सन्देशः कः? अस्माकं ये संस्कृतस्य अध्येतारः सन्ति अथ च यस्याः कस्यापि भाषायाः अथवा यस्य कस्यापि विषयस्य अध्येतारः सन्ति तैः सर्वैः संस्कृतं वस्तुतः ज्ञातव्यमेव। संस्कृतस्य ज्ञानं विना सः भारतवर्षं ज्ञातुमेव न शक्नोति। अस्माकं रामायणं महाभारतं यद् वर्तते तत् ऐतिहासिकं वर्तते। भारतस्य इतिहासं वयं यदि न जानीमः तर्हि भारतस्य परिज्ञानं न भवितुमर्हति। तथैव अस्माकं यः सांस्कृतिक परिवेशः वर्तते, अस्माकं या दार्शनिकी परम्परा वर्तते, अस्माकं या आध्यात्मिकी परम्परा वर्तते, अथ च विश्वबन्धुत्वस्य या अस्माकं भावना वर्तते, तासां वा सर्वेषां परिज्ञानाय संस्कृतस्य परिज्ञानम् आवश्यकम् अस्ति। अतः सर्वैः यत्किञ्चित् संस्कृतभाषायाः अध्ययनं करणीयमेव, अन्यथा तु तेषां जीवनम् अपूर्णमेव भवति इत्येव मम सन्देशः श्रोतॄणां कृते वर्तते। पाण्डेय महोदयाः, भवद्भिः संस्कृतभाषामवलम्ब्य प्रतिपादितैः वचोभिः वयम् अनुरञ्जिताः धन्याः। एतस्मै संवादाय भवद्भिः स्वीयः अमूल्यसमयः कल्पितः, तदर्थम् आकाशवाणी पक्षतः पौनः पुन्येन भवद्भ्यः हार्दाः धन्यवादाः, सादरं प्रणामाः। जयतु संस्कृतं। भवत्याः कृते मम धन्यवादाः, अथ च ये अस्माकं श्रोतारः सन्ति तेषां कृतेपि धन्यवादः अस्ति। धन्यवादाः रमाकान्त पाण्डेवर्येभ्यः। संस्कृत जगति प्रचल्यमानां वार्ताम् अवलम्ब्य प्रस्तुमः संस्कृत दिग्दर्शन प्रभागम्। प्रभागेऽस्मिन् संस्कृत कार्यक्रमाणां तादृशानां कार्याणाम् उल्लेखो भविष्यति। विभागोऽयं कथयति पुरुषोत्तम शर्मा। विगते शनिवासरे दिल्ली संस्कृत अकादम्या स्वतन्त्रता दिवसम् उपलक्ष्य अखिल भारतीयं संस्कृत कवि सम्मेलनम् आयोजितम्। अत्र सम्मेलने आमन्त्रित कविभिः राष्ट्रभक्तिमयं काव्यपाठं श्रावितम्। अगस्त त्रयोदश्यां रविवासरे संस्कृत संस्कृति विकास संस्थानेन आचार्य रामानुजन् स्मृति व्याख्यानम् आयोजितम्। अन्तर्जाल माध्यमेन आयोजिते व्याख्याने भारतीय संस्कृतौ नारीणां महत्त्वमिति विषये विद्वद्भिः वक्तव्यं प्रस्तुतम्।
केन्द्रीय संस्कृत विश्वविद्यालयेन देववाणी परिषदा PGDAV सान्द्य महाविद्यालयस्य संस्कृत विभागेन च नवदिल्ल्याम् आगामिने शनिवासरे राष्ट्रिया संगोष्ठी आयोजयिष्यते। अस्यां संगोष्ठ्यां संस्कृत साहित्ये पद्मश्री रमाकान्त शुक्लस्य अवदानमिति विषये चर्चा भविष्यति। केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रयागराजस्थे गंगानाथ झा परिसरे 15 दिवसीया संस्कृत भाषा शिक्षण कार्यशाला आयोजयिष्यते। एषा कार्यशाला सोमवासरात् प्रतिदिनं सायं 4 सार्ध 5 यावत् भविष्यति। प्रियमित्राणि, बालानां मनोरञ्जनाय मोदनाय च बालवल्लरी प्रभागम् अभिमुखीकुर्वन्तु। आयान्तु शृण्मः बालवल्लरी प्रभागम्। कथयति एनं प्रभागम् मम सहयोगिनी साधना शर्मा। बालाः कथं सन्ति? अद्य अहम् एकां कवितां श्रावयामि। कवितायाः शीर्षकः अस्ति वन्दे राष्ट्रम्। वन्दे राष्ट्रम् मातृरूपम्। वन्दे राष्ट्रम् पितृरूपम्। वन्दे राष्ट्रम् बन्धुरूपम्। वन्दे राष्ट्रम् देवरूपम्। वन्दे राष्ट्रम् मातृरूपम्। वन्दे राष्ट्रम् देवरूपम्। वन्दे राष्ट्रम् आत्मरूपम्। वन्दे राष्ट्रम् अखिलरूपम्। वन्दे राष्ट्रम् अखिलरूपम्। वन्दे मातरम्। वन्दे मातरम्। भवत्यै धन्यवादाः। श्रोतारः श्रूयन्ताम् एक भारत श्रेष्ठ भारत इति अनुभागः प्रस्तूयते मम सहयोगिनया मुदिता वेतालेन। प्रथमं वाक्यमस्ति पुराणस्य शाब्दिकः अर्थः कः? पहला वाक्य है पुराण का शाब्दिक अर्थ क्या है? मराठी में पुराण याचा अर्थ काय? द्वितीयं वाक्यमस्ति पुराण शब्दस्य अर्थः प्राचीनः अस्ति। दूसरा वाक्य है प्राचीन पुराण शब्द का अर्थ है। मराठी में पुराण या शब्दाचा अर्थ प्राचीन असं आहे। तृतीयं वाक्यमस्ति पुराणानां रचनायै कस्याः भाषायाः प्रयोगः अभवत्। तीसरा वाक्य है पुराणों की रचना के लिए किस भाषा का प्रयोग हुआ है? मराठी में पुराणांच्या रचनेसाठी कोणत्या भाषेचा प्रयोग झाला? चतुर्थं वाक्यमस्ति पुराणानां रचना मुख्यतः संस्कृत भाषायाम् अभवत्, परं कतिपय पुराणानि क्षेत्रीय भाषायामपि रचितानि। चौथा वाक्य है पुराणों की रचना मुख्यतः संस्कृत में हुई है, किंतु कुछ पुराण क्षेत्रीय भाषाओं में भी रचे गए हैं। मराठी में पुराणांची रचना मुख्यतः संस्कृत भाषेत झाली, पण काही पुराण क्षेत्रीय भाषेतही रचले गेले। पंचमं वाक्यमस्ति पुराणानां संख्या 18 सन्ति। पांचवा वाक्य है पुराणों की संख्या 18 है। मराठी में पुराणांची संख्या 18 आहे। धन्यवादाः। प्रियमित्राणि, अधुना समयो वर्तते समापनस्य। अग्रिमे अंके पुनरेकवारं नवीन विषयान् उररीकृत्य भवतां समक्षम् आगमिष्यामः वयम्। तावत्पर्यन्तम् जयतु संस्कृतम्, जयतु भारतम्।